एकम संतम च जुगम च जपश्यति सा पश्यति शन्नाशतो महाबाहु दुःखम आप्तम अजोगकाः जुगाजुक्ता मुनि ब्रह्मा न चिरने अधिगच्छति। युगाजुक्ता विशुद्धात्मा विहिता आत्मा जितेन्द्रिया सर्वभूतात्मा भूतात्मा पूर्वानपि न लिप्यते नैवं किञ्चित् अपरोमीति युक्ता मन्ना तदक्तभि पश्यन् स्थेनन् स्वेषं जिघ्रन् स्नानागच्छन् शापं शशान् ॐ स्वाहा प्रलपन् विसृजन् वृत्तान् निशन्ति निशन्नपि इन्द्रियानिन्द्रियाग्नेषु वर्तन्त इति धारयान् ब्रह्मनियादाय कर्माणि सङ्गत्यागात् करोति स विपदे स विपदेन स पापेन पद्मपद्मविबम्भशा गायन मनसा बुद्धा कैवल्य इन्द्रियाणि रमन् योगिनां कर्म कुर्वन्तः सङ्गं त्यक्तात्मनशुद्धये यक्ता कर्म फल त्यक्ता सन्तिम् आप्नोति नैष्ठिकीम् अयुक्त कामकारेण फले सक्त निबद्धते सर्वकर्माणि मनसा संनश्ये अस्ते सुगम्भषि नवोदारे पुरे देहि नैव कुर्वन्न कारण न कर्तिकं न कर्माणि लोकस्य श्रीज्योति प्रभु न कर्म फल संयोगं स्वभावस्था प्रवर्तते न आदत्ते कस्यचित् पापं न च एव सुकृतिं विभु अङ्गानि न आवृत्त ज्ञानं तेन मुच्यति जन्तवान् ज्ञानेन तु तज्ज्ञानं यस्यां नाशितात्मनः तेषाम् आदित्यवत् ज्ञानं तत्परं प्रकाशयति तत्परम् तद्बुद्धाय तदात्मानं तन्निष्ठा तत्परायणां गच्छन्ति पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाम् विद्या विनय सम्पन्ने ब्राह्मणे गोविहस्तिनी शुनि च एव सपाके च पण्डिता समदर्शिनः इह एवेतै जिता सर्ग येषां सम्ये स्थितं मनः निर्दोषां हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिता न प्रोरिष्यत् प्रियं प्राप न जेत् प्राप्य च प्रिया स्थिर बुद्धिर्शम्भूर ब्रह्म।